नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केंद्रम्। तस्य एषः संस्कृत भाषा दक्षता पाठ्यक्रमवर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। संस्कृत भाषा दक्षता पाठ्यक्रमस्य एषः व्यवहार प्रदीपः पुस्तकस्य एषः चतुर्थः पाठः। प्रथमः पाठः चतुर्थः पाठः। चतुर्थः पाठः। पाठ्यबिन्दु अस्ति हलन्त पुल्लिङ्गाः शब्दाः। के शब्दाः? हलन्त पुल्लिङ्गाः शब्दाः। सुन्दरम्। हलन्त इत्युक्ते हल अन्ते यस्य, हल अंत में है जिसके। हल अन्ते यस्य सह हलन्तः। हल है अंत में जिसके, वो हलंत। अच अन्ते यस्य सह अजन्तः। हल इत्युक्ते व्यंजनम। व्यंजन अक्षरम अन्ते यस्य, अंतिमम अक्षरम व्यंजन अस्ति यस्य शब्दस्य। यस्य शब्दस्य अंतिमम अक्षरम किमस्ति? व्यंजनम। सह व्यंजनान्तः। व्यंजनम पर्यायवाची शब्द हल। हल अन्ते यस्य सह हलन्तः। तर्हि हलन्त शब्दाः के सन्ति? गतवर्गे वयं दृष्टवन्तः, पठितवन्तः। भवत्सु कश्चन एकम् एकं हलन्त शब्दं वदति वा? कः शब्द? आमां वदतु। वणिज्। वणिज्। हाँ, प्रातिपदिकं वदतु। सुन्दरं। वणिज्। धीमान्। वणिज्। धीमत्। धीमान् अस्ति अत्र। आत्मन्। विद्वस्। महत्। सुन्दरम्। इतोपि सुहृत्। गुणिन्। सुन्दरम्। सूरज। हनुमान। सुन्दरम्। इतोपि गुणिन्। सुन्दरं। बहु उत्तमं। विद्वस्। समीचीनं। बहु उत्तमं। सुहृद। पर्याप्तं। हाँ, नामन शब्द पार्श्वे स्थापयामः। नामन शब्द अधुना भवन्तः अजन्त, हलन्त, पुल्लिंग, स्त्रीलिंग, नपुंसकलिंग किंचित किंचित अवगच्छन्ति। अतः वदामि नामन शब्दः हलन्त। सत्यं। नामन शब्दः पुल्लिंगः नास्ति। नामन शब्दः स्त्रीलिंगः नास्ति। नामन शब्दः नपुंसकलिंगः अस्ति। तर्हि नपुंसकलिंग पाठे वयं नामन शब्दं पठामः। इतोपि शब्दाः सन्ति बहवः, भवन्तः उक्तवन्तः। तर्हि अत्र प्रथमः शब्दः पाठ्यपुस्तके कः अस्ति? उदाहरणं किम् अस्ति? यजति। कः यजति? ऋत्विक् यजति। ऋत्विक् यजति। ऋत्विक् यजति। ऋत्विजौ यजतः। ऋत्विजः यजन्ति। ऋत्विक् ऋत्विजौ ऋत्विजः। प्रथमा विभक्ति एकवचनं, द्विवचनं, बहुवचनं। ऋत्विक् तथैव शब्दः अस्ति
वणिज, वणिक, वणिजौ, वणिजः, वणिक, वणिजौ, वणिजः। एवमेव तृतीयः जकारान्त शब्दः अस्ति भिषक् भिषज भिषक्, भिषजौ, भिषजः। सुंदरम। सम्राज, भिषक्, भिषजौ, भिषजः। जकारान्ताः त्रयः शब्दाः सन्ति। सम्राजौ सम्राजः जकारान्तः त्रयः शब्दाः सन्ति। ऋत्विक्, ऋत्विज, वणिज और भिषज। ऋत्विक्, ऋत्विजौ, ऋत्विजः समानम्। सम्राज शब्दः अपि जकारान्तः, किन्तु एतस्य रूपं भिन्नं। सम्राट्, सम्राजौ, सम्राजः। समीचीनम्। सम्राट्, सम्राजौ, सम्राजः। चकारान्तः एकः शब्दः अस्ति भवतां प्रयोगे। इतोपि बहवः शब्दाः सम्भवन्ति, किन्तु एकं शब्दं वयं पठामः मुख्यरूपेण। एकं शब्दं यदि जानीमः तर्हि एकक्षणम्। पयोमुख, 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 पयं शब्दः ठीक है। पयोमुख, पयोमुचौ, पयोमुचः। समीचीनम्। एवमेव इतोपि शब्दाः सन्ति। तकारान्त शब्दाः। तकारान्त शब्दानां विषये अहं किञ्चित् अनन्तरं वदामि। तकारान्त शब्दानां विषये किञ्चित् अनन्तरं वदामि। इतोपि अन्ये के शब्दाः सन्ति? हलन्त शब्दाः। कः वदति? महत्, धनवत्, नकारान्त योगिन, मंत्रीन, अधिकारिण, विज्ञानिन, विद्यार्थिन। सुंदर। नकारांत शब्दान् स्वीकुर्मः। मंत्रीन्, भगवान् सुंदरम्। अस्तिन् नकारांत शब्दस्य विज्ञानी, पर्याप्तम्। एकवारम् अहं वदामि। नकारांत शब्दानां परिचयः अस्ति प्रथमा विभक्ति एकवचने अंतिम अक्षर ई भवति अथवा अंतिमम अक्षरम आ भवति। नकारांत शब्दानां अंतिमम अक्षरम कदापि न भवति। भगवान् नकारान्तः नास्ति। धनवान्, बलवान्, बुद्धिमान्, शक्तिमान् प्रथमा विभक्ति एकवचने न अस्ति, किन्तु एषः शब्दः नकारान्तः नास्ति। एषः शब्दः नकारान्तः नास्ति। तर्हि एते शब्दाः कीदृशाः पश्यामः। तकारान्तः अस्ति। किन्तु ये नकारान्त शब्दाः सन्ति तेषाम् अन्तिमम् अक्षरम् ई भवति। मन्त्रिन्, मन्त्री, अधिकारिन्, अधिकारी। मन्त्रिन्, मन्त्री, अधिकारी, अधिकारी। योगिन्, योगी, योगी। योगी, बलिन्, बली, धनिन्, धनिन्, धनी, धनी, गुणिन्, गुणी, गुणी गुणिन्, गुणी।
योगिन योगी रोगिन योगी रोगी रोगी रोगिन रोगी भोगिन भोगिन भोगी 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 योगिन योगी वियोगिन योगी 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 वियोगी सुंदर एवं एते इकारान्तः दृश्यन्ते दर्शनेन एषः शब्दः इकारान्तः इति ज्ञानं भवति योगी मंत्री अधिकारी विद्यार्थी सन्यासी स्वामी एते शब्दाः प्रथमश्रवणेन ईकारान्तः इति बोधः भवति इति अनुमानं भवति किन्तु वस्तुतः एते शब्दाः इकारान्ताः न एते शब्दाः इकारान्तः न एते शब्दाः कीदृशाः तर्हि एते शब्दाः नकारान्तः हाँ नकारान्तः पुल्लिंग शब्दाः नकारान्त इत्युक्ते हलन्त पुल्लिंगाः शब्दाः हलन्त पुल्लिंग शब्दाः इति ज्ञानं भवति सम्यक् इतोपि नकारान्त पुल्लिंग शब्दाः अन्ये अपि सन्ति नकारान्त पुल्लिंग शब्दाः इतोपि सन्ति के के सन्ति शास्त्रिन् शास्त्री मायावीन् हाँ यस्य अन्ते आ तपस्वी आत्मा राजन् सत्यं शास्त्री शास्त्रं जानाति सः शास्त्री मायां जानाति मायावी मायावी तपस्वी यशस्वी एते शब्दाः अपि नकारान्तः मायाविन् तपस्विन् यशस्विन् मायाविन् तत्र मायी नहीं बना है मायाविन् तपस्विन् तपस्वी तपस्विनौ तपस्विनः मायावी मायाविनौ मायाविनः यशस्वी यशस्विनौ यशस्विनः हाँ एतेषां शब्दानां ज्ञानं कथं भवति विद्यार्थी शब्दः पुल्लिङ्गे अथवा स्त्रीलिङ्गे तर्हि दृष्ट्वा पश्यन्तु विद्यार्थी स्त्रीलिङ्गे विद्यार्थिनी इति ज्ञानम् अस्ति विद्यार्थिनी इति शब्दं वयं श्रुतवन्तः विद्यार्थी विद्यार्थिनी सन्यासी सन्यासिनी तपस्वी तपस्विनी अधिकारी अधिकारिणी तेजस्वी तेजस्विनी हाँ तेजस्वी तेजस्विनी श्रुतवन्तः खलु वयं तर्हि एतादृशाः शब्दाः सन्ति ते शब्दाः पुल्लिङ्ग शब्दाः तेषां परिवर्तनम् ईकारान् स्त्रीलिङ्गे अपि भवति तेजस्वी तेजस्विनी तर्हि तेजस्विनी स्त्रीलिङ्गे किन्तु तेजस्वी शब्दः पुल्लिङ्गे तेजस्वी शब्दः स्त्रीलिङ्गे नास्ति सन्यासी स्त्रीलिङ्गे भवति वा सन्यासिनी सन्यासिनी भवति तर्हि सन्यासी शब्दः पुल्लिङ्गे स्वामी स्वामिनी समीचीनं द्वितीयः नकारान्तः शब्दः एते शब्दाः सन्ति नकारात् पूर्वम् इकारः अस्ति ह्रस्व इकारः मन्त्र मन्त्रिन् अधिकार अधिकारिन् धन धनिन् बल बलिन् तर्हि अन्तिम अक्षर न बलिन् मन्त्रिन् अधिकारिन् विद्या अर्थ विद्यार्थः विद्यार्थिन् तो विद्यार्थिन् नकारात् पूर्वं ह्रस्व इकारः अस्ति नकारात् पूर्वं ह्रस्व इकारः अस्ति यदा प्रथमा विभक्ति एकवचनं भवति तत्र दीर्घ ईकारः भवति केवलम् एकस्थाने प्रथमा विभक्ति एकवचने
एकस्मिन् स्थाने एव दीर्घ ईकारः भवति, अन्यत्र पुनः कदापि दीर्घ ईकारः नास्ति। योगिन् योगी एकवारं दीर्घ, अन्यत्र सर्वत्र ईकारः सामान्यः एव। योगिनौ योगिनः। द्वितीया विभक्तिं तृतीया विभक्तिं वयम् अग्रे पठिष्यामः, तदा ज्ञानं भवति। तत्रापि ह्रस्व ईकारः दीर्घः नास्ति कुत्रापि, एकवारमेव। द्वितीयाः शब्दाः सन्ति, द्वितीये शब्दाः सन्ति आत्मन् राजन्। अधुना द्वौ शब्दौ वयं स्मरामः, आत्मन् राजन्। आत्मन् शब्दः नकारः अस्ति, नकारात् पूर्वं कः वर्णः, किम् अक्षरम्? आत्मन। वयं प्रमाणपत्र पाठ्यक्रमे वर्णविच्छेदं पठितवन्तः खलु? आं महोदय। आं महोदय। प्रमाणपत्र पाठ्यक्रमे वर्णविच्छेदं, तर्हि नकारात् पूर्वं वर्णविच्छेदं कृत्वा पश्यन्तु, अन्तिमम् अक्षरं न। नकारात् पूर्वं किम् अक्षरं? अधिकं हलन्त हलन्त अस्ति आत्मा आत्मन्। तर्हि म आत्मन् शब्दस्य वर्णविच्छेदं कः श्रावयति? आत्मन्। हाँ, श्वेता महोदया वदतु। अन्ये सर्वे ध्यानेन शृण्वन्तु, सम्यक् वदति अथवा न? स्वागतम्। आ अधिकं त हलन्त अधिकं म अधिकं न हलन्त। न न आंसर आउट किया जाए। अहं त वदामि। अधिकं अ अधिकं न हलन्त। पुनः एकवारं वदतु श्वेता महोदय। आ अधिकं त हलन्त अधिकं म हलन्त अधिकं अ अधिकं न हलन्त। सम्यक्। आ त म अ न। आ अधिकं त अधिकं म अधिकं अ अधिकं न। अ अधिकं न। नकारात् पूर्वं किं वर्णं, किम् अक्षरं, कः वर्णः? हलन्त अ। अधिकं हलन्त म अधिकं अवर्णः। समीचीनं। तर्हि नकारात् पूर्वम् इ अस्ति अथवा अ अस्ति, अक्षरद्वयमेव अस्ति। आत्मन् राजन्, अत्र नकारात् पूर्वम् अ अस्ति। मन्त्रीन् योगीन् गुणीन् बलीन् विद्यार्थीन् सन्यासिन्, अत्र नकारात् पूर्वं न अक्षरात् पूर्वम् इ अस्ति। इ अस्ति तर्हि एकत्र दीर्घम्, एकत्र दीर्घं करोतु प्रथमा एकवचने। किन्तु यदि नकारात् पूर्वम् अ अस्ति तर्हि त्रिवारं दीर्घं। प्रथमा विभक्ति अस्ति तत्र त्रिवारमपि दीर्घं भवति। आत्मा, आत्मानौ, आत्मानः। ठीक है। राजा, राजानौ, राजान। महात्मन् शब्द कः वदति रूपाणि प्रथमा एकवचने? महात्मा, महात्मानौ, महात्मानः। महात्मा, महात्मन् विरुद्धार्थ शब्दः दुरात्मन्। दुरात्मा, दुरात्मानौ, दुरात्मानः। दुरात्मानः। पुण्यात्मा, पुण्य आत्मा, पुण्यात्मा। पुण्यात्मा समीचीनं। पुण्य विपरीतं कः? पापात्मानौ पापात्मानः। प्रातिपदिकं पापात्मन्, पुण्यात्मन्, दुरात्मन्, महात्मन्, आत्मन्। स्पष्टं? तर्हि नकारान्तः शब्दः द्विविधः। नकारात् पूर्वम् अ अस्ति तर्हि आनौ, आनः। वदन्तु एकवारम्। आनौ, आनः। आनौ, आनः।
समीचीनं नकारात् पूर्वम् इ अस्ति तर्हि इ इनौ इनः नौ इनौ इनः समीचीनं नकारान् शब्दाः सन्ति एते अग्रे वणिक् वणिजौ वणिजः भिषज भिषजौ भिषजः ऋत्विज ऋत्विजौ ऋत्विजः एतान् भवन्तः तृतीयः शब्दः ये प्रयोगे आगच्छन्ति ते तकारान्तः किमन्तः शब्दः तकारान्त शब्देषु चत्वारः भेदाः सन्ति सामान्यरूपेण तान् भेदान् अग्रे अपि अहं पुनः स्मरणं कारयामि अधुना अत्र बहु अधिकं बलं मास्तु किन्तु एकं भवतां मनसि केवलं स्पष्टीकरणं भवतु अतः वदामि तकारान्त शब्दः चतुःप्रकारकः अत्र एकः शब्दः अस्ति पठति लिखति वदति हसति एकः शब्दः अस्ति कः पठति लिखति हाँ तर्हि पठति इति शब्दः अस्ति अथवा क्रियापदम् अस्ति क्रियापदमस्ति क्रियापदमस्ति हाँ किन्तु क्रियापदमस्ति तस्यापि शब्दरूपेण प्रयोगः सम्भवति अहम् अत्र लिखामि एकवारं चैट् बाक्स् पश्यन्तु भवन्तः अत्र उक्त्वा अपि वदामि अहं पठति अन्तिमम् इकारं निष्कासयतु दूरे करोतु डिलीट् करोतु किम् अवशिष्टं पठत् पठत् सुन्दरं बहु उत्तमं लिखति इकारम् अपसारयतु दूरे करोतु निष्कासयतु न आवश्यकं लिखत् लिखत किमपि क्रियापदमस्ति केवलं विशेषक्रियापदानि वयं पठितवन्तः तान् त्यजन्तु तानि क्रियापदानि अत्र मा स्वीकुर्वन्तु सम्यक् पठन् पठन्तौ पठन्तः इति रूपं भवति पठति क्रियापदमस्ति तर्हि शब्दः पठत् लिखति शब्दः लिखत् गच्छति गच्छत् क्रीडति क्रीडत् क्रीडत् हसति हसति खादति खादति पश्यति पश्यत् स्मरति स्मरत चिन्तयति आगच्छति हाँ अत्र विशिष्टं क्रियापदमस्ति करोति त्यजामः जानाति त्यजामः तेषां विषये भवति किन्तु किञ्चित् भेदः अस्ति अतः तानि क्रियापदानि वयम् अग्रे पठिष्यामः किन्तु अत्र वयं स्वीकुर्मः सामान्य क्रियापदानि पठति लिखति वदति हसति गायति चिन्तयति स्मरति शृणोति न श्रावयति आगच्छति नयति आनयति सम्यक् ददाति शृणोति जानाति गृह्णाति क्रीणाति अस्ति एतानि सर्वाणि विशेष तानि अधुना अत्र न स्वीकुर्मः तानि अनन्तरं द्रक्ष्यामः तर्हि एतेषाम् अन्तिम ति अस्ति एकवचनस्य ति निष्कासयामः तर्हि किम् अवशिष्टं भवति पठत् पठत लिखत हसत हाँ खादत् तर्हि एतेषां यदा प्रयोगः भवति एते शब्दाः भवन्ति अधुना पठत् लिखत् वदत् गच्छत् इति शब्दः एतेषाम् अर्थः समानः पठति पठत् समानः किंचित भेद अस्ति पठति पढ़ रहा है पठति मतलब पढ़ रहा है और पठत का अर्थ है पढ़ते हुए लिखति लिख रहा है या लिखता है और लिखत का मतलब लिखते हुए हसति कः अर्थः हंस रहा है हंस रहा है हसत और हसत हंसते हुए हुए हंसते हुए हंसते हुए
गच्छति जा रहा है जा गच्छति रहा है जा रहा है जा रहा है गच्छत जा रहा जाते हुए अस्तु जाते हुए भवतां कृते एकम् अभ्यासं ददामि सर्वे एकम् एकं क्रियापदम् एवं प्रकारेण वदन्तु अहं 7 छात्रान् पृच्छामि 7 लोगों को किसी को भी मैं पूछा हूं स्वेच्छया वदन्ति तर्हि स्वेच्छया वदन्तु नो चेत् अहं नाम स्वीकरोमि कः वदति सर्वप्रथमं पठति पठत् एवं नूतनं क्रियापदं स्वीकरोतु अहं न उक्तवान् अस्मि तादृशं वदतु अगर मैं बताऊं अहं खादामि धावति धावत् रेखा महोदय एकैकः वदतु सर्वे वदिष्यन्ति तर्हि अव्यवस्था भवति खादति खादत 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 न खादत हलन्त तकारांत शब्द अकारांत नास्ति पुनः एकवारं खादति खादत् हाँ सीमा महोदय वदतु धावति धावत् सुन्दरं धावति धावत् अन्यः कः वदति अहं वदामि धरतः अर्चना महोदया वदतु अनन्तरम् अवनी महोदय अनन्तरं रमेश महोदय अर्चना महोदय नमति नमत् वाह सुन्दरं नमति नमत् अवनी महोदय सुन्दरं वदति वदत् सुन्दरं बहु उत्तमं रमेश महोदय अर्चति अर्चत हाँ अर्चना महोदय अर्चति अर्चत अवनी भी एक क्रियापद है अवति मतलब रक्षति अवति मतलब रक्षति अर्चति मतलब अर्चनाम करोति अर्चत सुंदर दीपावली महोदय गायति गायत् सुंदर गायति गायत् उदाहरणाद्वारा स्पष्टम् अभवत् खलु अहं यद् वदामि तत् स्पष्टम् अब ये जो आपने परिवर्तन किया इकारं दूरे कृत्वा इकारं निष्कास्य इकारं दूरे कृत्वा सह शब्दः तत् प्रातिपदिकं गायत् पठत् नमत् लिखत रक्षत गच्छत आगच्छत और ये सभी शब्दों के अंतिम अक्षर है त एतेषाम् अंतिमम् अक्षरं किम् अस्ति तकारान्त अब ये जितने आपने शब्द क्रियापद से बनाए हैं इनके एक समान रूप बनेंगे मैं आपको चैट बॉक्स में भी लिख करके दे चुका हूं पठती का ठीक है देखिए आप पठति पठन पठन्तौ पठन्तः पठति वदन्तु पठति पठन् पठन्तौ पठति पठन्तौ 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 वदति हाँ, मिलित्वा वदामि वदन् वदन्तौ वदन्तः लिखति लिखति लिखन् लिखन्तौ लिखन्तः लिखन्तः गच्छति चलति अधुना एकमेकं पृच्छामि सर्वे वदन्ति एव शिल्पा महोदय भ्रमति ब्रह्मन ब्रह्मण ब्रह्मण आएगा कि ब्रह्मन आएगा ब्रह्मण आएगा ना सर न न भ्रमण भ्र है इसलिए ब्रह्मन भ्र है इसलिए हाँ न आएगा न ब्रह्मन ब्रह्मन्तौ ब्रह्मन्तः सुंदर आकृति हसत हसति प्राप्ति स्मरति नास्ति वा प्राप्ति अपर्णा महोदय बाला महोदय स्मरत स्मरति स्मरन् छात्रः स्मरत न नकार स्मरन् गच्छति
वाक्यम् अधुना मास्तु, केवलं रूपं वदतु, वाक्यम् अहं कारयामि अग्रे। स्मरन्तौ स्मरन्तः। सुन्दरं, बहु उत्तमं। स्मरन् स्मरन्तौ स्मरन्तः। गीता पटेल, गीता महोदय। महोदय। गायति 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 गायन्तौ गायन्तः। एकवचनं गायति गायन्तौ गायन्तः। एकवचनं सम्यक् वदतु। चैट् बाक्स् पश्यतु, अहं स्थापितवान् अस्मि। गायन् गायन् गायन्तौ गायन्। गायति क्रियापदमस्ति। प्रथमं गायत् इति शब्दनिर्माणं, क्रियापदतः शब्दनिर्माणं गायत्। एकवचने गायन्, द्विवचने गायन्तौ, बहुवचने गायन्तः। गीता मेहता, गीता महोदय। भवन्तः एवं प्रकारेण 10 क्रियापदानि स्वीकृत्य अथवा 15 क्रियापदानि स्वीकृत्य नोट्बुक् मध्ये एवं लेखितुं शक्नुवन्ति वा? आम्। पठति, लिखति, वदति, हसति, करोतु इति अनन्तरं करोमि। विशेषक्रियापदानि अधुना मध्ये मास्तु, विषयान्तरः भविष्यति, अतः पूर्वमेव अहं पक्षे कृतवान्। जानाति, करोति, शृणोति, विशेषक्रियापदानि ददाति, तानि अन्ते स्वीकुर्मः। भ्रमन् भ्रमन्तौ भ्रमन्, सम्यक् अस्ति, आकृति लिखितवती। तर्हि 15, 20, 25 भवन्तः लेखितुं शक्नुवन्ति। न्यूनातिन्यूनं 10 तु लिखन्तु। अधिकं लिखन्ति चेत् सम्यक् अभ्यासः भवति। अस्तु, भ्रमति बालकः, भ्रमति बालकः, भ्रमति बालकः, गच्छति। एकमेकं क्रियापदम् अस्ति, तर्हि भ्रमति, गच्छति, पठति। किन्तु अहं कार्यद्वयं करोमि। एकं कार्यं प्रथमं पठामि, अनन्तरं लिखामि। ध्यानेन शृण्वन्तु। अहं प्रथमं पठामि, अनन्तरं लिखामि। एकं कार्यं प्रथमम्, एकम् अनन्तरं। तर्हि अहं पठित्वा लिखामि। सत्यं खलु? पठितवन्तः पूर्वम्? अहं पठित्वा लिखामि, अहं लिखित्वा पठामि, अहं पश्यामि, वदामि, अहं दृष्ट्वा वदामि, अहं खादामि, पिबामि, खादित्वा पिबामि, भोजनं खादित्वा तक्रं पिबामि, भोजनं खादित्वा जलं न पिबामि। कार्यद्वयं, किन्तु एकं प्रथमम्, एकम् अनन्तरं। तर्हि त्वा प्रत्ययः। स्मरन्ति सर्वे आम् अथवा न? आम् महोदय। समीचीनम्। एकं कार्यं करोमि, किन्तु द्वितीयम् अग्रे करिष्यामि। एकं कार्यम् अधुना करोमि, द्वितीयम् अग्रे करिष्यामि। द्वितीयकार्यम् अधुना कृतवान् नास्मि। खादित्वा पठामि, अत्र खादित्वा इति सम्पन्नम् अस्ति। अनन्तरं पठामि, खादित्वा पिबामि, खादनं सम्पन्नम् अस्ति। किन्तु खादनं करोमि, किमर्थं करोमि? अग्रे पठिष्यामि, पठामि न। खादामि, अग्रे पठिष्यामि, तदर्थं खादामि। अथवा विद्यालयं गच्छामि, पठिष्यामि। अधुना पठनं न प्रारम्भं। प्रथमं क्रिया अस्ति गमनं, द्वितीयं क्रियाम् अग्रे करिष्यामि। पठितुं विद्यालयं गच्छामि, भोजनालयं गच्छामि, क्रिया अस्ति। प्रथमं गच्छामि भोजनालयम्, अनन्तरं क्रियां करिष्यामि, भोजनं खादिष्यामि। भोजनं खादितुं भोजनालयं गच्छामि। अत्र खादितुं, पठितुं, हसितुं, लेखितुं इति तुमुन् प्रत्ययम् अपि वयं पठितवन्तः। स्मरन्ति खलु? आम् अथवा न? आम्। त्वा प्रत्ययः तथा ल्यप् प्रत्ययः समानः, किन्तु त्वा प्रत्ययः तथा तुमुन् प्रत्ययः अत्र भेदः अस्ति। भेदः स्पष्टः सर्वेषाम्? अस्तु। त्वा प्रत्यय मध्ये एका क्रिया संपन्ना अस्ति, दूसरी वर्तमान में। भूतकाल तथा वर्तमान काल। एका क्रिया भूतकाले, द्वितीया वर्तमान काले। तर्हि त्वा प्रत्यय।
एका क्रिया वर्तमाने द्वितीया भविष्यकाले तर्हि कः प्रत्ययः? तुमुन् तुमुन् प्रत्यय। एतावत् स्पष्टं। किन्तु यदा एकस्मिन् समये क्रियाद्वयमपि वर्तमाने तदा एषः प्रयोगः भवति। अहं गायामि पठामि, अहं पठन् गायामि, पठनमपि चलति गायनमपि चलति। समकालं क्रियाद्वयं, समनन्तरं क्रियाद्वयं। अहं पठामि गायामि, अहं पठन् गायामि, त्वं पठन् गायसि, भवान् पठन् गायति, भवती पठन् गायति, सः पठन् गायति, सा पठन् गायति, एषः पठन् गायति। पठन् अत्र प्रथमपुरुष मध्यमपुरुष भेदः नास्ति। गायति, सः गायति, सा गायति, एषः गायति, एषा गायति, भवान् गायति, भवती गायति। अहं गायामि, अहं पठन् गायामि, भवान् पठन् गायति। अक्षय महोदयः लिखति अहं गच्छन् पश्यामि, अहं गच्छामि पश्यामि, गच्छन् पश्यामि। ये तीन काल के वाक्य एक समान हो गए। यदि पढ़कर खाता हूं तो त्वा प्रत्यय, पठित्वा खादामि। यदि पढ़ने के लिए खाता हूं, मैं इसलिए खा रहा हूं कि मैं अच्छे से पढ़ सकूं, तो पढ़ने की क्रिया अभी हुई नहीं है, खाने की हो रही है, पढ़ने की बाद में होगी। अहम पठितुम खादामि, लेकिन मैं पढ़ भी रहा हूं और खा भी रहा हूं। अहम पठन खादामि। तो पठत, लिखत, वदत, गच्छत, हसत, चिंतयत, स्मरत, ये शब्द बने। पठित्वा, लिखित्वा, हसित्वा, इनको कुछ नाम दिया था। कौन सा नाम है? प्रत्यय का नाम क्या है? त्वा प्रत्यय। पठितुम, खादितुम, लेखितुम, हसितुम, एतेषां प्रत्ययानामपि एकं नाम अस्ति। किं नाम? अस्तु। प्रत्ययद्वयस्य नाम जानन्, द्वयोः प्रत्ययोः। अत्रापि पठत्, लिखत्, वदत् इति एकः प्रत्ययः अस्ति। एषः अपि एकः प्रत्ययः। नाम वदामि आवश्यकम् अस्ति अथवा अग्रे कदाचित्? अहं जानामि आचार्य। अस्तु, अग्रे वदामः। अधुना नाम न स्वीकुर्मः, केवलं कार्यम् अत्र साधयामः। पठत्, लिखत्, वदत्, हसत्, गच्छत्। किन्तु अत्रापि एकः प्रत्ययः अस्ति इति कदाचित् पुनः आगच्छति विषय, स्पष्टीकरणं कुर्मः। अक्षय महोदयः जानाति, अन्येपि केचन छात्राः जानन्ति, किन्तु अग्रे वयं चर्चां कुर्मः। सर सिर्फ नाम बताइए ना प्रत्यय का। नाम बता दीजिए। आप तो नाम बताना। आवश्यकं नाम। आवश्यकम्। अरे भगवान्, अक्षय महोदय भवान् वदतु किं नाम? अस्तु। प्रत्ययस्य नाम शत्रु प्रत्ययः। अस्तु, अहं टैप् कृत्वा अपि स्थापयामि। क्षत्री, गुजरात मध्ये उत्तरभारते क्षत्री इति वदन्ति। महाराष्ट्रे गोवायां दक्षिणे शत्रु प्रत्ययः। शत्रु दुश्मन वाला शत्रु नहीं है, एषः मित्र प्रत्यय वस्तुतः। शत्रु नास्ति, शत्रु हाँ ऊपर ही अस्ति था। क्षत्रिय प्रत्यय की पहचान क्या है? पठती में से ई सुनाई नहीं देगा, तो पठ और अत। लिखती में लिख और अत, क्रियापद के पीछे अत जुड़ जाएगा। लिख अत, पठ अत, वद अत, हस अत। किंतु एतावतीं विस्तृतां प्रक्रियां वयं न गच्छामः, न प्रविशामः। तर्हि सामान्य रूपेण पठति पठत, लिखति लिखत, वदति वदत, हसति हसत। अब ये जो शत्रु प्रत्यय वाले शब्द है, उनके रूप बनेंगे अन, अन्तौ, अन्तः। एतत् आवश्यकम् अस्ति, एकवारं वदामः। अन, अन्तौ, अन्तः। पुनः एकवारं वदामः।
अन अन अंतौ अंत। अन्तः अन्तः। ठीक है, ये जितने भी क्रियापद से बने हुए शब्द हैं उन सब की एक समान व्यवस्था है। आपका प्रश्न था कि सर महान में महान महानतौ बनता है और धनवान धनवंतौ बनता है, ऐसा क्यों है? तो आपने दो को ही देखा, ये कि तीसरा शब्द की ओर आपका ध्यान गया कि नहीं गया, अभी मैं दिलाता हूं। तो यहां से शुरुआत कीजिए, अन अंतौ अंतः। हाँ, अधुना पंच क्रियापदानि अहं वदामि, मध्ये प्रश्नः मास्तु, केवलं प्रथमा विभक्ति रूपं वदन्तु। पठति, पठन् पठन्तौ लिखति, पश्यति, आरोहति, आरोहन्तौ आरोहः अवतरति, अवतरन्ति। अस्तु, एकम् इतोपि स्वीकुर्मः, स्मरति, स्मरन् स्मरन्तः। सुन्दरं। बालकः, अधुना वाक्यानि वदामि। बालकः जननीं स्मरति स्वपीति शयनं करोति निद्राति। बालकः जननीं स्मरति निद्राति। बालकः जननीं निद्राति। बालकः जननीं स्मरन् निद्राति। महोदय ऐसा बनेगा, अहम चलत गायामी। चलत गायामी एक वचन, चलत चलतौ है कि चलन चलन्तौ चलन्तः? अहम चलन गायामी। सुंदरम, अहम चलन गायामि, समीचीनम्। एतत् स्पष्टं सर्वेषाम्? आम्। अग्रे चलामः। आम्। समीचीनम्। अत्र द्वितीयः एकः शब्दः अस्ति धनवत्। धनवान, बलवान, बुद्धिमान, शक्तिमान। मान अथवा वान सुनाई देता, उस वान को छोड़ देते, व और म के भेद में नहीं जाते ज्यादा। ठीक है, यदि अ है, धन शब्द, धन शब्द है, धन का अ है, तो अ के बाद में व रहेगा। धन धनवान, बल बलवान, ई उ रहेगा तो म रहेगा। शक्ति शक्तिवान अथवा मान, शक्तिमान, ई के बाद में म। बुद्धि बुद्धिमान, बुद्धिमान, धी धी संकेत अस्ति, एषः संकेतः, अर्थः समान अस्ति। अ के बाद में व रहेगा, ई उ है तो म रहेगा। सामान्यः परिचयः। अत्र बहु भेदं न पश्यामः। धनवत्, अत्र धनवान, अत्र मूल शब्दः वत्। धनवत्, बलवत्, बुद्धिमत्, शक्तिमत्। अब मत अथवा वत् यदि अन्ते अस्ति तर्हि अत अन्ते अस्ति शत्रु, पठत् लिखत्, तर्हि अन अन्तौ अन्तः। यदि वत् अन्ते अस्ति, वत् अथवा मत्, तर्हि आन अन्तौ अन्तः। वत् अन्ते अस्ति तर्हि कथं प्रयोगः? आन अन्तौ अन्तः। परिवर्तनं किम् अस्ति? परिवर्तनं किम् अस्ति? केवलम् एक स्थाने आ भवति। कति स्थाने आ? एक। प्रथम एक वचने, प्रथमा एक वचने आ। तत्र पठन् पठन्तौ पठन्त, अत्र धनवत् धनवन् धनवन्तौ न, धनवान् धनवन्तौ धनवन्तः। बलवान् आ, बलवान् बलवन्तौ बलवन्तः। स्पष्टम्? आम् आचार्य। तर्हि एतादृशान् 10-20 शब्दान् वयं वदामः वा? वत् अन्ते, मत् अन्ते। कः वदति एकमेकं शब्दं? वदामि। वदतु वदतु। धीमान् धीमन्तौ धीमन्तः।
सुन्दरं रेखा महोदय उक्तवती। अवनी महोदय। शक्तिमान् शक्तिमन्तौ शक्तिमन्तः अपर्णा महोदय। बाला महोदय। बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः सुन्दरं। मीनाक्षी महोदय। हनुमन्तौ हनुमन्तः सुन्दरम्। आम् श्रीमान् श्रीमन्तौ श्रीमन्तः सुन्दरम्। इतोपि नूतनः शब्दः दीपावली महोदय, गीता महोदय। गतिमन्तौ भक्तिमन्तौ भक्तिमन्तः मतिमान् मतिमन्तौ मतिमन्तः। मति बुद्धि पर्यायवाची शब्द किन्तु मतिमान् बुद्धिमान् धीमान्। हाँ भक्ति शक्ति। हनुमान् हनुमन्तौ हनुमन्तः सुन्दरम्। भक्तिमन्तौ भक्तिमन्तः सुन्दरम्। शिल्पा महोदय। गतिमान् गतिमन्तौ गतिमन्तः वाह उत्तमम्। अश्विनी महोदय। श्रद्धावान् श्रद्धावन्तौ श्रद्धावन्तः ओ आ के बाद में व श्रद्धा श्रद्धावान। समीचीनम्। इतोपि कः वदति वाक्यं? ज्ञानवान् महात्मान् ज्ञानवान् महात्मानः आएगा सर। महात्मन शब्द नकारान्तः नास्ति, महात्मन तकारान्तः नास्ति, क्षम्यताम्। महात्मन महात्मा गुणवान् ज्ञानवान् आएगा आचार्य, ज्ञानवान आएगा। हाँ गुणवान ज्ञानवन्तौ ज्ञानवन्तः सुन्दरं। ज्ञानवान ज्ञानवन्तौ ज्ञानवन्तौ सुन्दर। हाँ शीलवान् शीलवन्तौ हिमवान् सुन्दरम्। हिमवन्तौ हिमवन्तः सुन्दर। वैशाली महोदय। उन्नति महोदय। शुचि। बलवन्तौ बलवन्तः सुन्दर। समीक्षा महोदय। अर्चना महोदय। एकमेकं वाक्यं। विद्वान् विद्वन्तौ विद्वन्तः। विद्वस् शब्द तत्र सकारान्तः शब्दः अस्ति। विद्वस् भिन्नः अस्ति, विद्वान् भिन्नः अस्ति। श्रद्धावान् श्रद्धावन्तौ श्रद्धावन्तः। विद्वान में विद्वत शब्द नहीं है, विद्वस् है। विद्वस्। सम्यक् उत्तमः प्रयत्नः सर्वेषां। हाँ विद्वान् विद्वांसौ विद्वांसः सत्यं। सः भिन्नः शब्दः किन्तु अस्तु उत्तमः प्रयत्नः। भवत् शब्दः भवान् हाँ। भवन्तौ भवन्तः। सुन्दरं। तर्हि अत्र एकं शब्दं वयं दृष्टवन्तः, वान् अथवा मान अन्ते अस्ति। उस वान या मान का अर्थ है वाला। जैसे गुणीन गुणवाला, ऐसे गुणवान गुणवाला। धनीन धनवाला, धनवान धनवाला। बलीन बलवान पर्यायवाची शब्द। वान अथवा मान बुद्धिमान शक्तिमान शक्तिवाला। एकः अर्थः स्पष्टम्। द्वितीयः शब्दः अस्ति भवत्। भवत् शब्दस्य अर्थे भववाला एवम् अर्थः नास्ति, किन्तु सः सर्वनाम शब्दः अस्ति, समानः अस्ति। भवत् शब्द एतस्य रूपमे भवान् भवन्तौ भवन्तः। तृतीये अपि शब्दाः सन्ति। तृतीय प्रकारस्य शब्दाः सन्ति। भवन्तः पूर्वं पठितवन्तः गतवर्षे, स्मरन्तु। अगच्छत् बालकः अगच्छत् पर्यायवाची वाक्यं वदति कोऽपि? बालक गतवान् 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 गतवत् बालकः गतवान्, बालकौ गतवन्तौ, बालकाः गतवन्तः। अत्र वत् अन्ते अस्ति, किन्तु तवतु प्रत्ययस्य वत्। वत् समानः, किन्तु बुद्धिमान का जो मान अथवा बलवान का जो वान है वहां पर अर्थ है वाला, और गतवान में जो वान है अंत में उसका अर्थ है गतवान गया। अर्थः भिन्न किन्तु रूपं समानं। गतवान् गतवन्तौ गतवन्तः, धनवान् धनवन्तौ धनवन्तः, अर्थः समानः। एतत् केवलं व्याख्यानम् अस्ति अवगमनार्थं। यदि अत्र अवतरति तर्हि डन्, बहु उत्तमं। न अवतरति तर्हि इतोपि उत्तमं, चिन्ता मास्तु। येषाम् अवतरति तेषां कृते अधुना, न अवतरति तेषां कृते पुनः अवसरः भविष्यति।
अस्तु तर्हि एकः अस्ति पठन् पठन्तौ पठन्तः लिखन् लिखन्तौ लिखन्तः द्वितीयम् अस्ति गतवान् गतवन्तौ गतवन्तः एक स्थाने आ अन्यत्र अन्तौ अन्तः अ आन् अन्तौ अन्तः सम्यक् अधुना तृतीय प्रकारस्य शब्दाः सन्ति तृतीय प्रकारस्य अधुना एकः एव शब्दः अस्ति भवतां पाठ्यक्रमे एकः एव शब्दः अग्रे आगच्छति तर्हि अन्यं शब्दम् अहं सूचयामि सम्प्रति एकः एव शब्दः ओन्ली वन महत् महत् महान महान्तौ महान्तः शुरुआत कहाँ से हुई थी अन अन्तौ अन्तः द्वितीय स्टेप आन अन्तौ अन्तः तृतीय स्टेप आन आन्तौ अन्तः अन्तः आन महान आन्तौ अन्तौ अन्तौ अन्तः आन्तः महान्तः महान महान्तौ महान्तः एतत् स्पष्टम ये तीनों का भेद याद रह जाएगा आम आम महोदय बहु कठिनम अस्ति न संस्कृतम आपने सरल कर दिया हाँ सर, हमारे लिए तो थोड़ा कठिन तो है। आपने सरल कर दिया लेकिन ये सब समझ यदि विधिम अवगच्छाम तर्हि सरलम विधिम न अवगच्छाम तर्हि कठिनम बुद्धौ प्रविशति तर्हि सरलम अत्र न गच्छति तर्हि कठिनम आम किंतु अत्र गच्छतु तदर्थं कश्चन उपायः आवश्यकः पठति लिखति वदति हसति क्रियापद द्वारा निर्मितम् अस्ति तर्हि अन अन्तौ अन्तः पठत लिखत वदत गच्छत खादत पिबत चलत भ्रमत सर्वम् यदि वान अथवा मान अन्ते अस्ति तर्हि आन अन्तौ अन्तः वाला अथवा भूतकाल अर्थद्वयम् बुद्धिमान बलवान शक्तिमान युक्तिमान मुक्तिमान सर्वं मान अथवा वान तर्हि आन अन्तौ अन्तः तृतीयः अस्ति केवलम् एकः शब्दः महान महत् महान महान्तौ महान्तः चतुर्थः शब्दः एकः इतोपि अवशिष्टः अस्ति तं वयम् अनन्तरं पश्यामः चलति वा न न त्रयाणां शब्दानां डैजेशन् भवतु अनन्तरं पश्यामः न न तादृशः अपि शब्दः तादृशः शब्दापि द्वित्राः सन्ति बहु अधिकाः न सन्ति प्रयोगे एकं शब्दम् अहं वदामि अत्र चैट बॉक्स मध्ये लिखामि चैट बॉक्स शेयर करोमि अत्र स्क्रीन शेयर टाइपिंग अपि रेकॉर्ड भवति मरुत् शब्दः कः शब्दः मरुत् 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 मरुतौ मरुतः एकः शब्दः मरुत् मरुत् मरुतौ मरुतः प्रातिपदिकं मरुत् अत्र त तौ तः द्वितीय शब्द अस्ति पठत् पठत् इति उदाहरणम् पठत का तो पठन हुआ ना हाँ मरुत् में कोई परिवर्तनम नास्ति किमपि परिवर्तनम नास्ति पठत में न हो जाता है पठन पठन्तौ पठन्तः तृतीय शब्द अस्ति बलवत् अथवा बुद्धिमत् अथवा धनवत् बुद्धिमत् लिखामि बुद्धिमत्
बुद्धिमान, बुद्धिमन्तौ, बुद्धिमन्तः। तृतीय शब्द। चतुर्थ शब्द महत्। एकवारं चैट बॉक्स भवतां सम्मुखे भविष्यति तर्हि इतोपि अवगमने सरलं भविष्यति। महान्, महान्तौ, महान्तः। पश्यन्तु चैट बॉक्स। तकारांत में 4 प्रकार के शब्द है। मरुत् और महत् अत्र अंगुलीगण्याः शब्दाः, 2-4 शब्द ही। अतः भवतां पाठ्यक्रमे एकमेव शब्दं वयं स्थापितवन्तः, मरुत्। किन्तु तेन किमस्ति, अवगमनं भवति। कुत्रापि मरुत्, मरुतौ, मरुतः प्रयोगः अस्ति तर्हि भवन्तः अवगन्तुं शक्नुवन्ति। एकवारं मिलित्वा वदामः। अहं शब्दं वदामि, भवन्तः प्रथमा विभक्ति एकवचनं वदन्तु। मरुत्, मरुत्, मरुतौ, मरुतः, मरुत्, मरुतः। मरुत् जैसा दूसरा शब्द 2-4 ही है, किंतु वयम एकमेव गणयामः। केवलम एग्जाम्पल, यत्र आगच्छति तत्र सूचयामि। अतः बहुचिंता, मरुत् विषये बहुचिंता मास्तु। अस्तु। सुहृत् पण अस्ति। न, सुहृत् दकारान्तः, सुहृत् दकारान्तः अस्ति। एक बृहत् आएगा सर, बृहत्, बृहतौ, बृहतः। नहीं, बृहत् शब्द भिन्न अस्ति। हाँ, एक भूभृत् शब्दः अस्ति, किन्तु सः उच्चारणे किञ्चित् जटिलः अस्ति, अतः न स्वीकरोमि। भूभृत् इत्युक्ते राजा, भूभृत्, भूभृतौ, भूभृतः। किन्तु एकं स्मरन्तु, केवलम् अस्ति इति, अस्तित्वम्। अस्तु। पठत्, लिखत्, वदत् क्रियापद अस्ति। तर्हि पठत् प्रथमा विभक्ति एकवचनं, द्विवचनं, बहुवचनं वदन्तु। पठत्, लिखत्, खादत्, सुंदर क्रियापदस्य। इदानीं वाला अर्थ अथवा भूतकाल। बुद्धिमत्, बुद्धिमान, बलवत्, क्रियापदम अस्ति, वर्तमान अस्ति तर्हि पठन्, पठन्तौ, पठन्तः। किन्तु भूतकाल अस्ति तर्हि पठितवान्, पठितवन्तौ, पठितवन्तः। पठति में भी क्रियापद है, किंतु पठन्, पठन्तौ वर्तमान काल, पठितवान्, पठितवन्तौ भूतकाल। हाँ, भूतकाल क्रियापद। पठित, पठितवत्, पठितवान्, पठितवन्तौ, पठितवन्तः। लिखितवत्, स्मृतवत्, महत्। चतुर्थ शब्द महान, सुंदरम। स्पष्टम अधुना सर्वेषां? सम्यक्। एतत् अहम् इतः कॉपी करोमि, भवतां वाट्सएप समूहे पेस्ट अपि करोमि। एतत् आवश्यकमस्ति। स्क्रीनशॉट अपि स्थापयितुं शक्नुवन्ति। कॉपी तथा पेस्ट। पठन् सम्यक् अस्ति। भवान् महान् अस्ति, भवन्तौ
महान्तौ स्तः भवन्तः महान्तः सन्ति। सर्वे उत्तमतया रूपाणि उक्तवन्तः भवन्तः महान्तः सन्ति। भवन्तः महान्तः सन्ति। अस्तु, धन्यवादः सर्वेभ्यः महद्भ्यः। अस्तु, तो ये तकारांत की क्या समस्या, आप किसी को महान की और बुद्धिमान बुद्धिमन्तों की शिकायत तो अधुना तो नास्ति। न न अद्य रात्रौ बुद्धिमान बलवान शक्तिमान इनके स्वप्न आने चाहिए। यदि स्वप्ने एतत् आगच्छति तर्हि स्मरणे तिष्ठति, नो चेत् पुनः पीडयन्ति एते। सत्यम। अतः अद्य रात्रौ निद्रायां मरुत् मरुतौ मरुतः मरुत् वहति मरुतौ वहतः मरुतः वहन्ति। अस्तु, अग्रे चलामः। किन्तु एकं सुभाषितम् अस्ति भवताम् उपयोगाय अस्ति, अहम् अत्र स्थापयामि। एक वारं राजा भोजः सभा मध्ये उपविशति। राजा भोजः सभा मध्ये उपविशति। यदा राजा भोजः सभा मध्ये उपविशति तर्हि राजा भोजस्य सभा मध्ये एकः प्रसिद्धः कविः अस्ति। भवन्तः जानन्ति वा? कालिदास। कालिदासः। कालिदास। हाँ, राजा भोजः तस्य प्रियं मित्रमस्ति कविः कालिदासः। कालिदासः। तर्हि राजा भोजः तथा कवि कालिदासः एतयोः मध्ये बहुवारं संवादः चलति, वार्तालापः चलति। वार्तालापः एव न, हासः परिहासः पीडनम् इत्यपि चलति। मित्राणि सन्ति, अतः परस्परं बहु किमपि कुर्वन्ति। एकवारं राजा भोजः एवमेव परिहासे एव कालिदासं वदति, मूर्ख। किं वदति? मूर्ख किं करोति अत्र भवान्? तर्हि कालिदासः मनसि कोपं न करोति, किन्तु एकं सुभाषितं वदति। यदि माम् अथवा भवन्तं कोऽपि वदति मूर्ख गच्छ इतः, तर्हि वयं किं कुर्मः? क्रोधं कुर्मः, कोपं कुर्मः। सत्यं खलु? किन्तु कालिदासः कोपं न कृतवान्। सः किं कृतवान्? पृष्टवान्। एकं सुभाषितं वदति, खादन्न गच्छामि हसन्न जल्पे गतं न शोचामि कृतं न मन्ये द्वाभ्यां तृतीयो न भवामि राजन् किं कारणं भोज भवामि मूर्खः। अत्र चैट बॉक्स मध्ये अहं स्थापयामि, भवन्तः द्रष्टुं शक्नुवन्ति सुभाषितं। खादन् न गच्छामि हसन्न जल्पे गतं न शोचामि कृतं न मन्ये द्वाभ्यां तृतीयो न भवामि राजन् किं कारणं भोज भवामि मूर्खः। हे राजन्, भवान् मां मूर्खः इति संबोधितवान्। मां मूर्खः इति संबोधितवान्, किन्तु मूर्खः भवति तस्य एतानि कारणानि। अहं कदापि खादन् न गच्छामि, भोजनं कुर्वन् खादन् कुत्रापि न गच्छामि। यदा खादामि तदा गमनं न करोमि, यदा गच्छामि तदा खादनं न करोमि। द्वितीयं हसन्न जल्पे, जल्पामि, जल्पे इत्युक्ते जल्पामि, वार्तालापं करोमि, किन्तु हसन्
न जल्पे, हसित्वा हसित्वा हसन हसन वार्तालापं न करोमि, हसामि तर्हि वार्तालापं न करोमि, वार्तालापं करोमि तर्हि न हसामि, अहं खादन् न गच्छामि, हसन न जल्पे, गतं न शोचामि, गतम इत्युक्ते नष्टं समाप्तं, धनं नष्टं धनं गतं तर्हि अहं न शोचामि, गृहं परिवारः व्यापारः कार्यं यदि गतं समाप्तं नष्टम् अभवत् तर्हि न शोचामि, शोचामि इत्युक्ते शोकं करोमि, न शोचामि शोकं न करोमि, यदि मम किमपि वस्तु मम किमपि कार्यं नष्टम् अभवत् तर्हि तस्य विषये अहं शोकं न करोमि। तर्हि हे राजन्, एकम् इतोपि कार्यमस्ति, द्वाभ्यां तृतीयः न भवामि, द्वाभ्यां तृतीयः न भवामि, यदा द्वौ जनौ परस्परं वार्तालापं कुरुतः, द्वौ द्वे मित्रे वार्तालापं कुरुतः, स्वामी अथवा भृत्यः स्वामी भृत्यौ वार्तालापं कुरुतः, पति पत्नी द्वौ वार्तालापं कुरुतः, राजा प्रजा वार्तालापं कुरुतः, द्वौ वार्तालापं कुरुतः, कौ अपि द्वौ, तयोः मध्ये अहं तृतीयः न भवामि, तेषां वार्तालाप मध्ये गत्वा किम् अस्ति अनावश्यकम् अहं दखलंदाजी अनावश्यकं व्यवधानं न करोमि। तर्हि हे राजन्, किं कारणम् अहं मूर्खः भवामि? मूर्खस्य एतानि लक्षणानि सन्ति, एतेषु लक्षणेषु एकमपि लक्षणम् अहं न पालयामि, कुत्रापि खादन् न गच्छामि, हसन् वार्तालापं कदापि न करोमि, गतं नष्टं विषय, ओ मम समीपे बहु धनम् आसीत् नष्टं, पूर्वम् एतदासीत् तदासीत्, तस्य विषये चिन्तयित्वा चिन्तयित्वा शोकं दुःखं वारं वारं न अनुभवामि, अस्ति तर्हि मम अस्ति, नष्टं तर्हि मम न आसीत् अतः नष्टं, मम अस्ति तर्हि नष्टं न भवति, नष्टं भवति तर्हि मम नास्ति, अहम् एतत् एव चिन्तयामि, अतः अहं कदापि गतं न शोचामि, अपि च द्वाभ्यां तृतीयः न भवामि, द्वयोः वार्तालापे व्यवधानं न करोमि, विघ्नं न करोमि, बाधां न करोमि, तर्हि हे राजन्, किं कारणम् अहं मूर्खः भवामि? अतः एषः संवादः अस्ति, संवाद मध्ये वार्तालाप मध्ये सुभाषित माध्यमेन मूर्खाणां लक्षणस्य अत्र बोधः अस्ति, मूर्खाणां लक्षणस्य अत्र वर्णनम् अस्ति, एतत् सुभाषितं मूर्खाणां लक्षणं तेषां लक्षणां त्याग एतस्य विषये बोधयति अस्मान्। अपि च अत्र खादन् हसन् इति क्रियापदयोः प्रयोगः अस्ति शत्रुप्रत्ययस्य, खादन् न गच्छामि, हसन् न जल्पे न जल्पामि, गतम् इति प्रयोगः भूतकालस्य अस्ति, अतः अत्र खादन् हसन् इति प्रयोगः तादृश, हसन् हसन्तौ हसन्तः, सम्यक् अग्रे चलामः। तर्हि अत्र तकारान्त शब्दस्य अपि बोधः अभवत्, एते पुल्लिङ्ग शब्दाः सन्ति। अधुना वयं हलन्त शब्दानां पाठम् एकवारं वाचनं कुर्मः, वाचयामः, वाचनं कुर्मः। अश्विनी महोदय, भवती करोति वाचनं वा? आम्। अस्तु, स्पष्टम् उच्चारणं, नेट्वर्क् सम्यक् अस्ति? आम् सम्यक् अस्ति। दोषरहितम् उच्चारणं करोतु। आम्। पृष्ठसङ्ख्या
नवपञ्चाशत् पाठ्यबिन्दु हलन्त पुल्लिङ्गशब्दाः पाठस्य नाम आप्तस्सु मित्रं जानीयात् आपत्सु द्वा- आपत्सु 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 मित्रं जानीयात् द्वापरयुगस्य कथा अस्ति। भगवान् श्रीकृष्णः द्वारकायाः राजा आसीत्। तस्य अनेके सहपाठिनः सुहृदः च आसन्। ते सर्वे मिलित्वा वने गाः चारयन्ति स्म। तेषु सुहृत्सु कृष्णः सुदामा च अन्तरङ्गौ सुहृदौ आस्ताम्। सुदामा कृष्णस्य अतीव प्रियः आसीत्। तस्मिन् कृष्णस्य भूयान् स्नेहः आसीत्। प्रौढे वयसि मथुरां विहाय कृष्णः द्वारकापुरीं गतवान्। तत्र सः राजा अभवत्। एवं तस्य बाल्यसुहृद्भ्यः साक्षात् सम्पर्कः विच्छिन्नः अभवत्। आरम्भात् एव सुदामा निर्धनः आसीत्। सः न केवलं कृष्णस्य सुहृत् आसीत्, किन्तु तस्य भक्तः अपि आसीत्। दारिद्र्यवशात् अद्यपि सुदामा महती कष्टे आसीत्, तथापि तत् प्रतिकाराय किञ्चित् न अकरोत्। सः केवलं कृष्णं भजति स्म। तद् दृष्ट्वा तस्य पत्नी तम् उक्तवती, आर्यपुत्र, भवतः सुहृद् इदानीं द्वारकायाः राजा वर्तते। भवान् तं मिलित्वा किमर्थं स्वकष्टविषये न सूचयति? सः भवतः साहाय्यम् अवश्यमेव आचरिष्यति। आदौ सुन्दरं, सुदामा बहु उत्तमम्। तद अग्रे धन्यवाद। पर्याप्तम्। अग्रे अक्षय महोदय, भवान् पठति वा? आं महोदय। कृपया पठतु। आदौ सुदामा तदर्थम् उद्यतः न अभवत्। स्वमतं सम्पोषयन् सः पत्नीं प्रबोधितवान्। स्वार्थाय सुहृदे कष्टं न दातव्यं किल? अपरञ्च किं त्वं न जानासि यत् कृष्णः इदानीं महान् राजा वर्तते। राजकार्येषु व्यग्रतया कदाचित् सः अस्मान् विस्मृतवान् स्यात्। अत एव एतादृशां स्थितौ केवलं स्वार्थाय तेन सह मम मेलनम् उचितं न भाति इति। सुदाम्नः मन्तव्यं श्रुत्वा तस्य पत्नी पुनः आग्रहं कृतवती, नहि आर्यपुत्र, कृष्णस्य विषये मया बहुधा श्रुतमस्ति। सः तु विद्वान्, गुणग्राही, सरुत्प्रेमी, भक्तानाम् उद्धारकः, दरिद्राणां च पोषकः अस्ति। अतः सः एवं न आचरिष्यति। भवान् एकवारं गत्वा तं मिलतु, स्वकष्टं च श्रावयतु इति। पत्न्याः आग्रहेण उत्साहितः सुदामा द्वारकायात्रायै सज्जः अभवत्। पद्भ्यां गच्छन् सः द्वारकां प्राप्तवान्। राजद्वारे राजकर्मचारिणः तस्य प्रवेशं न अनुमतवन्तः। राजा कृष्णः मम सुहृद् अस्ति इति सुदामा स्वपरिचयं प्रस्तुतवान्। किन्तु कर्मचारिणः तस्य वाचि न विश्वसितवन्तः।
एतस्य परिहासं कृतवन्तः। अस्मिन् एव अवसरे कृष्णः दूरात् सुदामानं दृष्ट्वा स्वयं तत्र आगतवान्। आलिङ्गनपूर्वकम् अभिनन्द्य सः सुदामानम् अन्तःपुरं नीतवान्। सुन्दरं पर्याप्तम्। शिल्पा महोदय, भवती पठति वा अग्रे? हाँ महोदय। कृपया। परिचयं सम्प्राप्य सत्यभामा सुदाम्नः पादौ प्रक्षाल्य वस्त्राञ्चलेन प्रोञ्छितवती। आगमनसमये सुदाम्नः पत्नी कृष्णस्य कृते पृथुकान् प्रेषितवती। सुदामा संकोचवशात् तान् न निष्कासयति स्म, परन्तु अनवधानात् यदा पोट्टलिका अधः पतिता तदा कृष्णः झटिति ताम् उन्मोच्य सहर्षं पृथुकान् खादितवान्। सुदामा राजप्रासादे कतिचित् दिनानि उषित्वा रिक्तहस्तः एव गृहं प्रत्यागतवान्। सः इच्छन् अपि संकोचवशात् स्वप्रयोजनविषये मित्रं वक्तुं न पारितवान्। परन्तु भगवान् भावग्राही वर्तते। सः कथ्यम् अकथ्यं सर्वं तथ्यं जानाति। गृहम् आगत्य सुदामा दृष्टवान् यत् तस्य गृहस्य रूपं परिवर्तितम् अस्ति। तस्य पत्नी अपि बहुमूल्ये आभूषणैः अलङ्कृता वर्तते। बहुमूल्यैः। तस्य पत्नी अपि बहुमूल्यैः आभूषणैः आप बोल रहे हैं बहुमूल्यैः आभूषणैः सुन्दर अलङ्कृता वर्तते। पुनः एकवारं। तस्य पत्नी अपि बहुमूल्यैः आभूषणैः अलङ्कृता वर्तते। एतत् सर्वं कथं घटितम् इति विषये सुदामा आश्चर्यं प्रकटितवान्। श्रीमन्, भवतः गमनात् परं कश्चन बालकपथिकः अस्माकं गृहम् आगतवान्। तस्य आगमनमात्रेण एतत् सर्वं स्वतः अजायत इति पत्नी तं सूचितवती। तत् श्रुत्वा नूनम् एतत् कृष्णस्य कार्यम् अस्तीति सुदामा ज्ञातवान्। सुन्दरं, बहु उत्तमं। पाठस्य नाम आपत्सु मित्रं जानीयात्। आपत्सु मित्रं जानीयात्। बहुमूल्यैः ऐः बहुमूल्यैः आभूषणैः। किञ्चित् अभ्यासं करोतु, सम्यक् अस्ति। अन्यथा इतोपि अग्रे अस्ति अस्माकं गृहम् आगतवान्। प्रायः वयं सर्वे वदामः प्रकटितवान्, आगतवान्। आगतवान् त हलन्तः, हलन्तः नास्ति। आगतवान्। पठितवान् न, पठितवान्। लिखितवान्, लिखितवान्। प्रेषितवती, प्रेषितवती। एतत् एकं परिष्कारं सर्वे अपि कुर्वन्तु, यस्य यस्य दोषः भवति। इतोपि अग्रे अस्ति अन्तिमां पङ्क्तिं पश्यन्तु। तस्य आगमन मात्रेण, आगमन न हलन्तः अस्ति वा, आगमन मात्रेण। एवं बहुधा वयं वदामः, अनवधानं भवति, कदाचित् अहमपि वदामि। तर्हि एतादृशं ध्यानं शनैः शनैः वयं स्थापयामः,
दक्षताम् आसादयामः, दक्षतां प्राप्नुमः। दक्षता पाठ्यक्रमः अस्ति, तर्हि एतादृशीं पठनदक्षतां पठनकौशलं प्राप्तव्यम्। तस्य आगमनमात्रेण एतत् सर्वं स्वतः अजायत अथवा अजायत। अजायत। हाँ, अजायत। अधुना पर्यन्तं प्रमाणपत्र पाठ्यक्रमं पठितवन्तः। तत्र अपठत्, अलिखत्, अखादत्, अहसत् इति अभ्यासः अस्ति। अतः अत्र अपि तादृशः अभ्यासः भवति, किन्तु एषः किञ्चित् भिन्नः प्रयोगः। एतस्य विषये वयम् अग्रे पठिष्यामः, तदा इतोपि स्पष्टीकरणं भविष्यति। किन्तु अधुना पठनसमये वयं ध्यानं स्थापयामः। एतत् सर्वं स्वतः अजायत। कूर्दते अकूर्दत, शोभते अशोभत, कंपते अकंपत, लभते अलभत। एतादृशाः धातवः सन्ति आत्मनेपदस्य, तेषां भूतकाले अजायत न अजायत। अखादत् सम्यक् अस्ति, खादति अखादत्, किन्तु जायते अजायत, कंपते अकंपत। किंचित किंचित एतत् अवधानमपि वयं कुर्मः। उत्तमं पठितवन्तः त्रयः अपि, त्रिभ्यः अपि अभिनन्दनानि, धन्यवादः। अस्तु, पश्यन्तु, वयं जीवनं जीवामः। जीवने वयं बहु किमपि कार्यं कुर्मः। अस्माकं जीवनस्य कृते वयं बहुविधानि कार्याणि कुर्मः। पठनं, लेखनं, गृहकार्यं। यदा वयं बालकाः स्मः तर्हि पठनं कुर्मः। विशेषरूपेण पठनम् अस्माकं कार्यं, ज्ञानस्य प्राप्तिः, ज्ञानस्य अर्जनं। यदा वयं पठनं सम्पन्नं कुर्मः तर्हि तस्य पठनस्य उपयोगं कुर्मः, विनियोगं कुर्मः। कश्चन यदि अभियान्त्रिकी अथवा तन्त्रज्ञः अस्ति, तन्त्रविद्यां पठितवान्, इंजीनियरिंग, तर्हि सः तेन मार्गेण समाजस्य अथवा राष्ट्रस्य कार्यं करोति, सेवां करोति, धनम् अर्जयति। कश्चन राजनीतिज्ञः अस्ति, सः राजनीतिं करोति, धनं सम्पादयति, परिवारसञ्चालनं करोति। अपि च कश्चन शिक्षकः अस्ति, सः अध्यापनं करोति, वृत्तिं करोति, अध्यापनेन स्वस्य आजीविकां चालयति, समाजस्य उपकारं करोति। कश्चन भिन्नः अस्ति, सर्वे भिन्न भिन्नाः, संगणकज्ञः अस्ति, वैमानिकः अस्ति, चालकः अस्ति, पाचकः अस्ति। समाजे पाचकस्य अपि बहु महत्वं भवति, भवति खलु। अद्यत्वे तु विशेषेण, अद्य रविवासरः अस्ति, चलतु, सः भोजनालयः उत्तमः अस्ति नगरे, तत्र गच्छामः। अद्य पाकः मास्तु, अद्यत्वे पाचकस्य अपि बहु मानम् अस्ति। अतः समाजे बहुविधाः वृत्तयः सन्ति। वयं वृत्तिः कुर्मः, सर्वम् आवश्यकम्। एकः प्राणी इति आधुनिकाः वदन्ति। समाजे तस्य व्यवहारं दृष्ट्वा मनुष्यः कदापि एकाकी स्थातुं न शक्नोति, स्वयमेव सर्वाणि कार्याणि साधयितुं न शक्नोति। अपि च सर्वाणि कार्याणि धनेन सम्पादितानि भवन्ति इत्यपि नास्ति। सत्यं खलु? धनेन बहूनि कार्याणि सिद्ध्यन्ति, किन्तु सर्वाणि न सिद्ध्यन्ति। धनं विनापि जीवनं न चलति, व्यवहारः न सिद्ध्यति, किन्तु धनेन एव सर्वाणि कार्याणि न सिद्ध्यन्ति। अतः कुत्र कुत्रचित् धनं कार्यं न करोति, तादृश अवस्थासु अस्माकं सहायतां कोऽपि करोति, तं वयं किं वदामः? मित्रं। मित्रं, सुहृद, सखा, सुहृद। सः सुहृद भवति, सः धन अपेक्षयापि अधिकं सहायं करोति। तस्य सहायतायां स्वार्थः न भवति, निस्वार्थरूपेण करोति। सः अस्माकं कदाचित् सहायतां करोति, कदाचित् वयं तस्य सहायतां।
तस्य सहायस्य मूल्यं न भवति, बहु अमूल्यं भवति। सा सहायता बहुमूल्या भवति। तस्य ऋणात् वयं धनं दत्वा अनृणाः भवितुं न शक्नुमः। एतादृशं मित्रम् अस्माकं सर्वेषामपि जीवने भवति, आवश्यकं भवति, अपि च भवति एव। भवति खलु? आम्। मित्रं यदि जीवने अस्ति तर्हि जीवनं सरलं भवति। कष्टमये काले अपि आनन्दस्य अनुभूतिः भवति। निराशायाः समये अपि आशायाः सञ्चारः भवति। अनारोग्यं भवति तदापि वयम् आरोग्यस्य अनुभूतिं कुर्मः। केवलं मित्रं मया सह अस्ति, अहम् एकाकी नास्मि इति। तर्हि मित्रतायाः आवश्यकतां वयम् अनुभवामः। एतादृश अवस्थायाम् अस्माकं कृते आदर्शमित्ररूपेण इतिहासस्य एका वास्तविकी घटना अस्ति। वयं पठामः वा तां घटनां? जानन्ति सर्वे एतां घटनां? वयं मित्रदिनम् अपि आचरामः। कदा भवति मित्रदिनं? 5th August. भवति वा फ्रेंडशिप डे कदा भवति? फ्रेंडशिप डे 14 5th तारीख August. 14 को है। 5th अगस्त? अहं न जानामि। 14 अप्रैल। सर्च कुर्वन्तु, गूगल सर्च कुर्वन्तु। गूगल सर्च कुर्वन्तु कदा भवति? फ्रेंड्स डे कदा भवति? 1 अगस्त। 1 अगस्त? अस्तु, अहं सर्च कृत्वा पश्यामि। 7th August Sunday। 7th August? The first Sunday of August. Sunday। अस्तु, अगस्त मासस्य प्रथम संडे। अस्तु, तर्हि यदा फ्रेंडशिप डे भवति, मित्रता दिनं भवति, तदा वयं सर्वाधिकं कस्य चित्राणि प्रसारयामः? कृष्ण सुदामा चित्र। कृष्ण इतोपि रामनः। कृष्णस्य सुदामा वयं कुर्मः। मित्राणि तु बहूनि सन्ति संसारे। कृष्ण सुदामाः। एतयोः एव चित्राणि वयं किमर्थं प्रसारयामः? यतोहि तत्र भगवान् कृष्णः राजा आसीत्, राजपुत्रः आसीत्। सुदामा ब्राह्मणपुत्रः आसीत्। राजा आसीत्, तस्य समीपे अपारं धनम् ऐश्वर्यं भवति। ब्राह्मण स्वार्थस्य कृते धनसञ्चयं कदापि न करोति। वर्तमानकालः भिन्नः अस्ति। अत्र ब्राह्मणः अपि धनसञ्चयं करोति। वर्तमानकालस्य किन्तु प्राचीनकाले ब्राह्मणः कदापि धनसञ्चयार्थं परिश्रमं न करोति स्म। सः स्वस्य अधिकाधिकं कालं समाजस्य बालकानां पाठनाय, युवकानां पाठनाय व्ययं करोति स्म। धनार्जनं तस्य कार्यं न आसीत्। अतः सः पाठनार्थं कदापि शुल्कं न स्वीकरोति स्म। अद्य वयं शुल्कं स्वीकुर्मः, सः शुल्कं स्वीकर्तुं शक्नोति स्म, किन्तु न स्वीकरोति स्म। शुल्करूपेण प्रतिदिनम् एकैकस्य गृहं गच्छति, तत्र भिक्षाटनं करोति स्म। समाजस्य कार्यं करोमि,
समाजः मम पालनं करोति इति व्यवस्था आसीत्। सा व्यवस्था तत्काले व्यवहारिकी आसीत्, उचिता आसीत्। वर्तमान काले कदाचित् न सम्भवति। अतः वयं भिन्नरूपेण पश्यामः। विद्यालयेषु शुल्कं भवति, शुल्कविषये मातापितॄणां युद्धमपि भवति, संघर्षः अपि भवति, प्रतिवर्षं शुल्कं वर्धयन्ति, समस्या। प्राचीनकाले तथा न आसीत्। तर्हि यदा गुरुकुलं बालकः प्रविशति तर्हि राजपुत्रः भवतु अथवा निर्धनपुत्रः भवतु, ब्राह्मणः भवतु, क्षत्रियः भवतु, वैश्यः वा भवतु, शूद्रः वा भवतु, सर्वेषां पुत्राः यदा गुरुकुलं प्रविशन्ति सर्वेषां कृते समाना व्यवस्था भवति स्म। यस्मिन् कटे आसने ब्राह्मणः उपविशति तत्रैव राजपुत्रः उपविशति, यस्मिन् कटे राजपुत्रः उपविशति तत्रैव ब्राह्मणः। उच्च नीच इति भेदः न आसीत्। सः गुरुकुलस्य सा व्यवस्था। किन्तु तदनन्तरमपि यदा श्रीकृष्णः राजा भवति, ब्राह्मणः सुदामा स्वगृहं गच्छति, सः ब्राह्मणवृत्त्या जीवनं चालयति, स्वार्थाय किमपि न अर्जयति। तादृशी स्थिति मध्ये अपि श्रीकृष्णः राजा भूत्वापि स्वमित्रं बालसखायं सुदामानं न विस्मरति। सः सुदामानं न विस्मरति। अतः आदर्श मैत्री अस्ति। धनं, राज्यं, ऐश्वर्यं तयोः मैत्री मध्ये बाधां न जनयति। अतः सा मैत्री भौतिकदृष्ट्या बहु उपरि अस्ति, आदर्शा अस्ति। अद्यापि आदर्शमित्ररूपेण निस्वार्थ भावेन श्रीकृष्णः सुदाम्नः साहाय्यं कृतवान्। अपि च सुदामा अपि निस्वार्थ भावेन श्रीकृष्णस्य भक्तिं करोति स्म, मैत्रीं निर्वहति स्म। अतः तस्य विषये एव वयम् एकं पाठं पठितुम् इच्छामः वा? अस्माकं आदर्श मैत्री एतस्य इतिहासम्, एतस्य कथां वयं पाठमाध्यमेन पठितुम् इच्छामः वा? आम्। तर्हि एषः पाठः अस्ति। आदर्शवाचनरूपेण त्रयः अत्र पठितवन्तः, अश्विनी महोदया, शिल्पा महोदया, अक्षय महोदय च। भवन्तः पुस्तकं दृष्ट्वा एकवारम् एतं पाठं पुनः पठन्तु। आगामी वर्गे वयम् एतस्य विषये पठामः। यदा पाठं पठामः तदा पाठ्यबिन्दुं न विस्मराम। पाठ्यबिन्दुः कः अस्ति अस्माकं? हलन्त पुल्लिङ्ग शब्दाः। यदा पाठे शब्दः आगच्छति, कः शब्दः आगच्छति? हलन्त पुल्लिङ्ग शब्दाः। भगवान् श्रीकृष्णः द्वारकायाः राजा आसीत्। वाक्यं वयं पठामः। भगवान् श्रीकृष्णः द्वारकायाः राजा आसीत्। भगवान् इति शब्दः यदा दृष्टिपथम् आगच्छति, भगवान् इति शब्दं वयं यदा पठामः तदा एव भगवान्, भगवन्तौ, भगवन्तः, राजा आसीत्। राजा इति शब्दं वयम् उच्चारयामः तदा मनसि राजा, राजानौ, राजानः इति बोधः भवतु, इति ज्ञानं भवतु। राजा नकारान्त पुल्लिङ्ग शब्दः, भगवान् तकारान्त पुल्लिङ्ग शब्दः। भगवान् नकारान्तः नास्ति, तकारान्तः अस्ति इति बोधः भवतु। एवं वयं पाठं पठामः, एकवारम् अथवा द्विवारं, किन्तु सम्यक् रूपेण वयं पाठं पठामः। आगामी वर्गे वयम् एतं पाठं स्वीकरिष्यामः। तर्हि पठित्वा आगच्छन्तु। अत्र पर्यन्तं गृहकार्यं सर्वे पूर्णं कृतवन्तः स्युः अथवा कस्यचित् अवशिष्टम् अस्ति? आम्, कृतवान्। अवशिष्टम् अस्ति तर्हि पूर्णं कुर्वन्तु। समयेन सह अस्माकं पाठः सम्पन्नः भवति। शनैः शनैः समयः समाप्तिं प्रति गच्छति। छात्राः सन्ति, तेषां यदि परीक्षा अस्ति तर्हि ते अधुना परीक्षायाः सिद्धतां कुर्वन्तु, किन्तु परीक्षानन्तरं शीघ्रं गृहकार्ये अपि अवधानं कुर्वन्तु।
अत्रैव वयं पाठं सम्पन्नं कुर्मः। शान्तिमन्त्रं वदामः। सर्वे म्यूट् कुर्वन्तु। प्रथमां पङ्क्तिम् अहं वदामि, पुनः तामेव पङ्क्तिं प्रारम्भतः वयम् अन्तपर्यन्तं मिलित्वा वदामः। हस्तद्वयं नमस्कारमुद्रायां, नेत्रे निमीलिते। ॐ सर्वे भवन्तु सुखिनः। ॐ सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु। मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमः। सभी को सादर नमस्ते। पुनर्मिलामः। नमो नमः। नमो नमः। शुभरात्रि। नमो नमः शुभरात्रि शुभरात्रि। शुभरात्रि। रमेश महोदय, रिकॉर्ड भवति वा? अधुना पश्यतु।